ओम श्री गुरुभ्यो नमः। हरि ओम। भूत्वा क्षेत्रे विशुद्धे भूत्वा क्षेत्रे विशुद्धे भूत्वा क्षेत्रे विशुद्धे द्विजगणनिलये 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 भूत्वा क्षेत्रे विशुद्धे द्विजगणनिलये भूत्वा क्षेत्रे विशुद्धे द्विजगणनिलये भूत्वा क्षेत्रे विशुद्धे द्विजगणनिलये रौप्यपीठाभिधाने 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 भूत्वा क्षेत्रे विशुद्धे द्विजगणनिलये रौप्यपीठाभिधाने भूत्वा क्षेत्रे विशुद्धे द्विजगणनिलये रौप्यपीठाभिधाने भूत्वा क्षेत्रे विशुद्धे द्विजगणनिलये रौप्यपीठाभिधाने तत्रापि ब्रह्मजातिः तत्रापि ब्रह्मजातिः तत्रापि ब्रह्मजातिः त्रिभुवनविशदे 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 तत्रापि ब्रह्मजातिस्त्रिभुवनविशदे तत्रापि ब्रह्मजातिस्त्रिभुवनविशदे तत्रापि ब्रह्मजातिस्त्रिभुवनविशदे मध्यगेहाख्यगेः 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 तत्रापि ब्रह्मजातिस्त्रिभुवनविशदे मध्यगेहाख्यगेः तत्रापि ब्रह्मजातिस्त्रिभुवनविशदे मध्यगेहाख्यगेः तत्रापि ब्रह्मजातिस्त्रिभुवनविशदे मध्यगेहाख्यगेः पार्यूराज्याधिराजः पार्युराज्याधिराजः पार्युराज्याधिराजः पुनरपि बदरीं पुनरपि बदरीं पुनरपि बदरीं पार्यूराज्याधिराजः पुनरपि बदरीं पार्युराज्याधिराजः पुनरपि बदरीं पार्युराज्याधिराजः पुनरपि बदरीं प्राप्य कृष्णं च नत्वा प्राप्य कृष्णं च नत्वा प्राप्य कृष्णं च नत्वा पार्यूराज्याधिराजः पुनरपि बदरीं प्राप्य कृष्णं च नत्वा पार्युराज्याधिराजः पुनरपि बदरीं प्राप्य कृष्णं च नत्वा पार्युराज्याधिराजः पुनरपि बदरीं प्राप्य कृष्णं च नत्वा पार्यूराज्याधिराजः पुनरपि बदरीं प्राप्य कृष्णं च नत्वा पार्युराज्याधिराजः पुनरपि बदरीं प्राप्य कृष्णं च नत्वा पार्युराज्याधिराजः पुनरपि बदरीं प्राप्य कृष्णं च नत्वा कृत्वा भाष्याणि सम्यक् कृत्वा भाष्याणि सम्यक् कृत्वा भाष्याणि सम्यक् व्यतनुत च भवान् व्यतनुत च भवान् व्यतनुत च भवान् कृत्वा भाष्याणि सम्यग् व्यतनुत च भवान् कृत्वा भाष्याणि सम्यक् व्यतनुत च भवान् कृत्वा भाष्याणि सम्यक् व्यतनुत च भवान् भारतार्थप्रकाशम् भारतार्थप्रकाशम् भारतार्थप्रकाशम्
प्रकाशम् कृत्वा भाष्याणि सम्यग्व्यतनुत च भवान् भारतार्थप्रकाशम् कृत्वा भाष्याणि सम्यग्व्यतनुत च भवान् भारतार्थप्रकाशम् कृत्वा भाष्याणि सम्यग्व्यतनुत च भवान् भारतार्थप्रकाशम् भूत्वा क्षेत्रे विशुद्धे द्विजगणनिलये रौप्यपीठाभिधाने तत्रापि ब्रह्मजातिस्त्रिभुवन विशदे मध्यगेहाख्य गेहे पार्योराज्याधिराज पुनरपि बदरीं प्राप्य कृष्णं च नत्वा कृत्वा भाष्याणि सम्यग्व्यतनुत च भवान् भारतार्थप्रकाशम् भूत्वा क्षेत्रे विशुद्धे द्विजगणनिलये रौप्यपीठाभिधाने तत्रापि ब्रह्मजात्रिस्त्रिभुवनविशदे मध्यगेहाख्यगेहे पार्योराज्याधिराजः पुनरपि बदरीं प्राप्य कृष्णं च नत्वा कृत्वा भाष्याणि सम्यग्व्यतनुत च भवान् भारतार्थप्रकाशम् भूत्वा क्षेत्रे विशुद्धे द्विजगणनिलये रौप्यपीठाभिधाने तत्रापि ब्रह्मजातिस्त्रिभुवनविशदे मध्यगेहाख्यगेहे पार्योराज्याधिराज पुनरपि मदरीं प्राप्य कृष्णं च नत्वा कृत्वा भाष्याणि सम्यग्व्यतनुत च भवान् भारतार्थप्रकाशम् श्रीकृष्णार्पणमस्तु।